जनवरी मासस्य 11 दिनाङ्के भानुवासरे कर्नाटकराज्यस्य बागलकोटनगरे शारदाभगिन्या चालित संस्कृतसम्भाषणशिबिरस्य समारोपसमारम्भकार्यक्रमः आसीत्। कार्यक्रमस्य मुख्य अतिथिः डाक्टर् प्रमोद् मिर्ची महोदयः। कार्यक्रमाध्यक्षः विजयपुरनगरतः निवृत्तसंस्कृतप्राध्यापकः GR अम्बली महोदयः। विजयपुरनगरतः वणिकः संस्कृतभारत्याः कार्यकर्ता रामसिंग रजपूत महोदयः। अभियन्ता प्रवीण अम्बली महोदयः। विजयपुरनगरतः अधिवक्ता नीलकण्ठमहोदयः च तत्र वेदिकायाम् उपस्थिताः आसन्। कार्यक्रमे अहमपि उपस्थिता आसम्। बहु प्रीत्या शारदामहोदये मामपि आमन्त्रितवती आसीत्। कार्यक्रमे 50 अधिकशिबिरार्थिनः बहु उत्साहेन संस्कृतलघुनाटकं, गायनं, श्लोकपठनं, सुभाषितं, संस्कृतसम्भाषणम् इत्यादीनि कृतवन्तः। तत्र गत्वा अहं बहु आनन्दिता जाता।